सर्वत्र देवी नाम संकीर्तनं श्रीमहादेव्यै नमः। ओम श्री गुरुभ्यो नमः। देवी नारायणीयं दशकम् 5 सुद्युम्न कथा। जाता सुतेला मनुसप्तमस्य सम्प्रार्थितोऽनेन मुनिर्वसिष्ठः शम्भो कटाक्षेण सुतां कुमारं चक्रे सकालेन बभूव राजा। सुद्युम्ननामा मृगया विहारी गतो हयारूढ इलावृतं सः स्त्रीत्वं पुनः प्राप्य सुतं हिमांशोर्वव्रे पतिं पुत्रमसूत चैषाम् न्यवेदयत्सा गुरवे वसिष्ठायैषा कदाचिन्निजपुंस्त्वकामम् तत्साधनार्थं हरमेव दद्यौ मुनिः प्रसन्नस्तमुवाच शम्भुः। इलावृतं मा पुरुषः प्रयाति चेत् स्वस्त्वबला तदैव एवं मया निश्चितमेव सौम्य गौर्याः प्रसादाय भवान् प्रियो मे। न पक्षभेदोऽत्र ममास्ति गौरी भवांश्च तृप्तौ भवतां मदीयौ इतः परं तस्य मनोरपत्यं मासं पुमान् स्याद् वनिता च मासम्। एवं शिवोक्तेन मनोरपत्यं लब्ध्वा च पुंस्त्वं धरणीं शशास स्त्रीत्वे जहर्म्येषु निनाय कालं जनो न चैनं नृपमभ्यनन्दन् पुरूरवस्यात्मसुतेऽर्पयित्वा राज्यं विरक्तो वनमेत्य भूपः श्रीनारदाल्लब्धनवार्णमन्द्रो भक्त्या सदध्यौ भवतारिणीं त्वाम् सिंहाधिरूढामरुणाब्जनेत्रां त्वां सुप्रसन्नामभिवीक्ष्य नत्वा स्तुत्वा च भक्त्या स्थिरपुंस्त्वमेष लेभेदसायुज्यमवापचान्ते। अम्मे नारायण देवी नारायण लक्ष्मी नारायण भद्रे नारायण अम्मे नारायण देवी नारायण लक्ष्मी नारायण भद्रे नारायण। शौर्यं न वीर्यं न च पौरुषं मे नैवास्तिजस्त्रीसहजातितिक्षा मूढो न जानाम्यशुभं शुभं च देयं त्वया मे शुभमेव मातः। पश्यानि मादः प्रवरान् गुरुं स्त्रीकारुण्यतो मां सुपथा नयन्तु सत्सङ्गसम्भावितचित्तवृत्तिर्भवानि ते देवि नमः प्रसीद। भवानि ते देवि नमः प्रसीद। भवानि ते देवि नमः प्रसीद। सर्वत्र देवी नाम संकीर्तनं श्रीमहादेव्यै नमः। ओम श्री गुरुभ्यो नमः।